महा इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। केन्द्रीय मंत्रिमण्डलेन आगामी 10 वर्षाणां कृते 40,8,820,000,000 व्ययेन संशोधिता उड़ान इति क्षेत्रीय संपर्क योजनायाः विस्तारः स्वीकृतः। नवदेहल्यां मन्त्रिमण्डलस्य उपवेशनानन्तरं सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् एतस्याः योजनायाः अन्तर्गतं क्षेत्रीय सम्पर्कं वर्धयितुं विद्यमान अविमानपट्टनेभ्यः 100 नूतनानि विमानपट्टनानि विकसितानि भविष्यन्ति। एतेन दुर्गमक्षेत्रेषु वायुसम्पर्कः सुदृढो भविष्यति तथा च द्वितीय तृतीय श्रेण्याः नगरेषु आर्थिक विकासः व्यापारः पर्यटनं च वृद्धिं प्राप्स्यन्ति। योजनायाः अस्याः मुख्यम् उद्देश्यं सामान्य नागरिकेभ्यः सुलभं स्वल्पव्यययुक्तं च विमानयानस्य सौविध्य प्रदानम् अस्ति। पश्चिम एशिया विषये सर्वकारेण आहूतं सर्वदलीय उपवेशनं संसद भवन परिसरे प्राचलत्। रक्षामन्त्री राजनाथ सिंहः उपवेशनस्य अध्यक्षतां कुर्वन् आसीत्, यस्मिन् केन्द्रीय गृहमन्त्री अमित शाहः, विदेशमन्त्री एस जयशंकरः, पेट्रोलियम मन्त्री हरदीप पुरी, संसदीय कार्यमन्त्री किरेन रिजिजू, जेडीयू कार्याध्यक्षः संजय झा, राजीव रंजन सिंहः च उपस्थिताः आसन्। सर्वकारेण सामाजिक सञ्चालीय माध्यमेषु प्रसारितानां सूचनानां स्पष्टं खण्डनं विहितं, यत्र प्रधानमन्त्री उज्ज्वला योजनायाः अन्तर्गतं एलपीजी रिफिल इति पञ्जीकरणस्य समयसीमायां परिवर्तनम् इति 45 दिनानि यावत् प्रतिपादितं। पेट्रोलियम प्राकृतिक वाथेन्दन मन्त्रालयेन स्पष्टीकृतं यत् एतासु वार्तासु उज्ज्वलतरायाम् एककूप्य संयोजनाय 25 दिनानि तथा च द्विकूप्य संयोजनाय 35 दिनानि इति यत् तथ्यं प्रसारितं तत् सर्वथा भ्रमात्मकम् अस्ति। मन्त्रालयेन सूचितं यत् ईदृशः कोऽपि परिवर्तननिर्णयः न स्वीकृतः। मन्त्रालयेन प्रतिपादितं यत् रिफिल पञ्जीकरणस्य वर्तमानायां समयसीमायां किमपि परिवर्तनं न जातम्। एषा व्यवस्था पूर्ववत् नगरक्षेत्रेषु 25 दिनात्मका तथा ग्रामीणक्षेत्रेषु 45 दिनात्मिका स्थिरा वर्तते। योजनायाः संयोजनस्य वा स्वरूपं किमपि भवेत्, किन्तु पञ्जीकरणनियमः पूर्ववत् अपरिवर्तितः एव स्थास्यति। गुजरातस्य विधानसभायां समान नागरिक संहिता UCC इति विधेयकं स्वीकृतम् इति गुजरात राज्यस्य मुख्यमन्त्री भूपेन्द्र पटेलः उक्तवान्। सामाजिक अन्तर्जालीय पटले श्री शाहः अवदत् यत् देशे प्रत्येकस्य नागरिकस्य कृते समानं विधिः भवेत् इति भाजपेति दलस्य आरम्भादेव सङ्कल्पः अस्ति। सः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भाजपेति दलस्य राज्यसर्वकाराः अस्मिन् विषये निरन्तरम् अग्रे गच्छन्ति। लोकसभया ध्वनिमतेन 26,200,000 वित्तविधेयकः पारितः। अस्य विधेयक उद्देश्यं 2000 27 इति वित्तीयवर्षाय केन्द्रसर्वकारस्य वित्तीय प्रस्तावानां प्रभावीकरणम् इति वर्तते। छत्तीसगढ़ राज्ये माओवादी संघटनस्य शीर्षनेत्रा पापाराव इत्यनेन सह आहत्य 18 माओवादिनः ह्यः आत्मसमर्पणं कृतवन्तः, यस्मिन् 7 महिलाः सन्ति। पापारावः माओवादी संघटनस्य राज्य क्षेत्र समितेः सदस्यः आसीत्। तस्य उपरि 25 लक्षरूप्यकाणां पुरस्कारोऽपि आसीत्। आत्मसमर्पणावधौ ते अनेकानि शस्त्राणि अपि समर्पितवन्तः। नवरात्रोत्सवस्य सप्तमे दिने प्रधानमन्त्री नरेन्द्र मोदी ह्यः भगवत्याः कालरात्र्याः आशीर्वादं गृहीतवान्। सामाजिक सञ्जालीय सन्देशे संस्कृत सुभाषितं प्रकाशयन् श्री मोदी प्रार्थितवान् यत् देवी
देवी कालरात्रिः सर्वेषां जीवने साहसं संकल्पं सफलतां च वर्धयेत्। प्रधानमन्त्रिणा प्रतिपादितं यत् देव्याः आराधना भक्तैः सह अभिनवम् आत्मविश्वासं जनयति, सर्वान् च नूतन ऊर्जा भावेन पूरयति। राज्यसभया षड्विंशत्यधिक-द्विसहस्रतमस्य उभयलिङ्गव्यक्ति संशोधन विधेयकं विचारार्थम् अनुमोदनार्थं च स्वीकृतम्। अयं विधेयकं परह्यः लोकसभया विपक्षिदलानां बहिर्गमनस्य मध्ये ध्वनिमतेन पारितम्। अयं विधेयकः उभयलिङ्गवर्गं पुनः परिभाषितुं प्रयतते, यस्मिन् स्वप्रत्यक्षीकृत लिङ्गपरिचयस्य प्रावधानं निष्कासितं, तथा च केचन सामाजिक सांस्कृतिक परिचयाः ट्रान्स्मेस्क्युलिन् इति वर्गाः च अस्य परिधेः बहिः कृताः सन्ति। नवदिल्ल्यां षड्विंशत्यधिक-द्विसहस्रतमवर्षस्य अन्तर्राष्ट्रीय चलच्चित्र महोत्सवः IFFD ह्यः राष्ट्रिय राजधान्यां भारतमण्डपे आरभ्यत। ह्यः आरभ्य अस्य मासस्य 31 दिनाङ्कपर्यन्तम् अयं महोत्सवः प्रचलिष्यति। दिल्ल्याम् आयोजिते अन्तर्राष्ट्रीय चलच्चित्र महोत्सवे 47 देशानां 300-100 प्रदर्शनानि प्रदर्श्यन्ते। भारतीय अन्तर्राष्ट्रीय चलच्चित्रोत्सव क्षेत्रस्य प्रसिद्धाः सदस्याः अपि उपस्थिताः भविष्यन्ति। भारत ऋतु विभागेन IMD इत्यनेन आन्ध्रप्रदेशे, मध्यप्रदेशे, महाराष्ट्रे, तेलंगाना प्रदेशे च वृष्ट्या सह तीव्रवायोः पूर्वानुमानं प्रकटितम्। आगामि दिनद्वयोः कर्णाटकराज्ये, उपहिमालयीये पश्चिमबङ्गप्रदेशे, विदर्भे, सिक्किम प्रदेशे च एतादृशेः स्थितेः अपेक्षा वर्तते। केरल, माहे प्रदेशयोः उष्ण आर्द्र ऋतोः पूर्वानुमानम् अपि विभागेन प्रकटितम् अस्ति। इति वार्ताः। धन्यवादाः।